लुण्टाकः भैरवः स्वीकृतं कार्यं परित्यक्तुम् अनिच्छन् दृढवती त्रिविक्रमः पुनः अपि यथा पूर्वं वृक्षस्य समीपं गत्वा वृक्षस्य उपरि विद्यमानं शवम् अवतार्य स्कन्धे आरोप्य श्मशानाभिमुखं प्रस्थितवान्। तदा शवान्तर्गतः वेतालः उक्तवान्, हे राजन्, अस्मिन् मध्यरात्रसमये भयानके अस्मिन् श्मशाने अत्यन्तं पारश्रम्यतः भवतः मनोबलं दृष्ट्वा आश्चर्यमेव अनुभवामि अहम्। तस्य कारणं प्रायः भवता प्रजापालने अनुस्रियमाणः दोषरहितः धर्मः स्यात्, किन्तु कदाचित् केचन दीर्घकालं यावत् अनुसृतस्य अपि न्यायनियमस्य दण्डनीतेः च विरुद्धं निर्णयं स्वीकुर्वन्ति तात्कालिकस्य मनोदौर्बल्यस्य कारणेन। तस्य उदाहरणत्वेन लुण्टाकस्य भैरवस्य कथां वदामि। मार्गश्रमपरिहाराय तां शृण्वन् गच्छतु इति। अनन्तरं वेतालः कथाम् आरब्धवान्। पूर्वं मन्दारदेशं मणिध्वजः नाम राजा पालयति स्म। सः विवेकी, धैर्यवान्, पराक्रमी च आसीत्। न्यायपालने सः अत्यन्तं कठोरः आसीत्। चौर्यं कृतवतः हस्तौ एव कर्तयति स्म सः। लुण्टाकस्य तु निश्चयेन मरणदण्डं भवति स्म। तथापि तस्य राज्ये लुण्टाकानां बाधा तु न्यूना न जाता। मन्दारदेशस्य प्रतिवेशिनः सौवीरदेशस्य च मध्ये एकं गहनं वनम् आसीत्। तस्मिन् वने विद्यमानैः लुण्टाकैः प्रजाः पीडिताः भवन्ति स्म। मणिध्वजः सैनिकाः बहुवारं तेषां लुण्टाकानां ग्रहणस्य प्रयत्नं कृत्वा विफलाः जाताः आसन्। तस्य कारणम् अपि आसीत् यत् वने निलीय स्थातुं लुण्टाकानां बहूनि रहस्यस्थानानि आसन्। तस्मिन् वने भैरवनामकः एकः महालुण्टाकः आसीत्। बाल्ये एव तस्य पिता दिवङ्गतः इति कारणेन अल्पे एव वयसि सः लुण्टाकानां गणस्य प्रमुखः जातः आसीत्। मार्गे गच्छतः धनिकान् अवरुध्य सः विना परिश्रमं लुण्ठनं करोति स्म। धनिकाः तेन मार्गेण गच्छन्तः सन्ति इति वार्ता यदा ज्ञायते स्म, तदा सः अनुचरैः सह गत्वा युक्ते समये तान् आक्रम्य लुण्ठनं करोति स्म। कदाचित् भैरवस्य अनुचराः कश्चित् सन्न्यासिनं कपटवेषधारिणं राज्ञः गूढचारं भावयित्वा बद्ध्वा भैरवस्य समीपम् आनीतवन्तः। सः वस्तुतः सन्न्यासी एव इति विषयं यदा ज्ञातः, तदा एतं वनात् बहिः प्रेषयित्वा आगच्छन्तु इति अनुचरान् आज्ञापितवान् भैरवः। किन्तु सन्न्यासी ततः अगच्छन् भैरवम् उक्तवान्, वत्स, अहं केनचित् उद्देशेन एव एतत् गहनम् अरण्यं प्रविष्टवान् अस्मि। अहं काश्चित् योगसाधनां कुर्वन् अस्मि। तत्र एकाग्रता अत्यन्तम् आवश्यकी। यदा अहं ध्याने भवामि तदा केनापि मया सह सम्भाषणं न करणीयम्। किन्तु अद्यपर्यन्तम् अहं यत्र यत्र ध्यानार्थम् उपविष्टवान्, तत्र सर्वत्र अपि केनचित् पथिकेन वनवासिना वा मम तपोभङ्गः क्रियते स्म। ते आगत्य किमपि पृच्छन्ति स्म एव। अतः किञ्चित् कालं यावत् ध्यानार्थं भवतः अस्यां वसतौ वासं कर्तुम् अवसरं ददातु इति। सन्न्यासिनः प्रार्थनाम् अङ्गीकुर्वन् भैरवः तस्मै आवश्यकाः व्यवस्थाः कल्पयित्वा स्वयं तस्य योगक्षेमं दृष्टवान्। सन्न्यासिनः तपः निर्विघ्नं प्राचलत्। एकस्मिन् दिने सन्न्यासी भैरवम् आहूय, भोः, अधुना घर्मकालः आरब्धः अस्ति, अतः अहं हिमालयं गमिष्यामि। यद्यपि जनानां पीडनम् एव भवतः वृत्तिः, तथापि भवान् मम सेवां बहु समीचीनतया कृतवान्, यत् तेन अहं नितरां सन्तुष्टः अस्मि। अन्येषां सम्पादः अपहरणं पापकरम् इति भवान् जानाति एव।
जीवननिर्वहणाय तु अनेके उत्तमाः मार्गाः सन्ति, अतः भवान् एतं हीनमार्गं परित्यजतु इति बोधितवान्। तदा भैरवः, श्रीमन्, पापपुण्यादिकविषये मादृशाः किं वा जानन्ति? मम पितामहस्य कालतः अपि अस्माकं वृत्तिः एषा एव। ते किमर्थं लुण्टाकाः अभवन् इति तु अहं न जानामि। अपि च खड्गविद्यां विना अन्यां कामपि विद्याम् अहं न जानामि। यदि अहम् एतत् कार्यं त्यजेयं तर्हि महाराजः मह्यं किमपि कार्यं दद्यात् वा? निश्चयेन न। बद्धानां चोराणां कृते कठिनदण्डस्य दानात् ऋते अस्माकं महाराजः किं वा जानाति इति दीर्घं निश्वस्य उक्तवान्। भैरवे परिवर्तनम् आनेतुम् अशक्तः सन्यासी अन्ते, भोः, यत् योग्यम् इति अभासत तत् अहं भवन्तम् उक्तवान्। इतः परं भवान् यथा इच्छति तथा करोतु। भवान् बहु श्रद्धया मम सेवां कृतवान्, तदर्थं प्रत्युपकारं कर्तुम् इच्छामि अहम्। मया ज्ञातं कश्चित् मन्त्रं भवन्तम् उपदिशामि। यदा भवान् तं जपति तदा अनुक्षणम् एव भवान् एकः शिशुः भविष्यति। तदा पुनः भवतः नूतनजीवनस्य आरम्भः भविष्यति। किन्तु कदापि भवान् भैरवत्वेन पुनः परिवर्तितः न भविष्यति। एतं सम्यक् स्मरतु। आवश्यकतायां सत्याम् एव एतं जपतु इति उक्त्वा भैरवं तं मन्त्रम् उपदिष्टवान्। एवं सति कदाचित् सौवीरदेशस्य धनस्य आवश्यकता उत्पन्ना। मन्दारदेशस्य राजा मणिध्वजः शूरैः सैनिकैः युक्तेन दलपतिना सह धनं प्रेषितवान्। किन्तु तद्धनं सौवीरदेशेन न प्राप्तम् एव। सैनिकानां दलपतेः च का गतिः जाता इति वार्ता अपि न ज्ञाता। अतः वने विद्यमानैः लुण्टाकैः एव किमपि कृतम् अस्ति इति निश्चितवान् मणिध्वजः। अतः सः स्वयं महत्या सेनया सह गत्वा वने विद्यमानं लुण्टाकानां रहस्यस्थानम् आक्रान्तवान्। तदा भैरवः बद्धः। महाराजः सभायां तस्य विचारणं यदा कृतवान् तदा सः उक्तवान् यत् दलपतेः सैनिकानां च विषये अहं किमपि न जानामि इति। किन्तु अहं लुण्टाकः न इति सः न उक्तवान्। मणिध्वजः यद्यपि भैरवस्य वचने विश्वसितवान्, तथापि भैरवः लुण्टाकः आसीत् इति कारणेन तस्य मरणदण्डं तु विहितवान् एव। राजाज्ञानुसारं दण्डनं सप्ताहाभ्यन्तरे दातव्यम् आसीत्। अतः भैरवः भटैः कारागृहे स्थापितः। भैरवः स्वदुःस्थितेः कारणेन चिन्ताक्रान्तः अभवत्। तदा सन्यासिना उपदिष्टः मन्त्रः तेन स्मृतः। अनन्तरदिने रक्षकभटः प्रातः आगत्य कारागृहस्य द्वारम् उद्घाट्य यथापूर्वम् अन्तः गतवान्। सुप्तवतः भैरवस्य उत्थापनाय यदा सः आच्छादकम् आकृष्टवान् तदा तत्र एकः शिशुः तेन दृष्टः। अनुक्षणं जागरितः शिशुः रोदनम् आरब्धवान्। तदा दिग्भ्रान्तः सः भटः अन्यान् जनान् अधिकारिणं च आहूतवान्। द्वारं तु यथापूर्वं कीलितम् आसीत्। पलायनाय कोऽपि अन्यः मार्गः न आसीत्। अधिकारी किञ्चित् धैर्येण तं शिशुम् उन्नीय परीक्षितवान्। तस्य शिशोः दक्षिणकपोले क्षतस्य चिह्नम् आसीत्। तदा अधिकारी स्मृतवान् यत् भैरवस्य दक्षिणकपोले अपि क्षतस्य चिह्नम् आसीत् इति। तस्मिन् शिशौ भैरवस्य सादृशम् अपि तेन लक्षितम्। अतः भैरवः एव शिशुरूपेण परिवृत्तः अस्ति इति तु ज्ञातम्। किन्तु शिशोः कथं वा मरणदण्डः दातव्यः इति तेषां चिन्ता आरब्धा। अधिकारी समस्यां परिहर्तुं न शक्तः। अतः सः शिशुना सह राजसभां गत्वा प्रवृत्तं सर्वं मणिध्वजं निवेदितवान्।
तदा मणिध्वजः सभायाः अभिप्रायं पृष्टवान्। तदा सभायाम् उपविष्टः वणिक्प्रमुखः प्रमोदगुप्तः उत्थाय, महाराज, शिशोः रूपेण विद्यमानः एषः वस्तुतः भैरवः एव। दुर्भेद्यत्वेन ख्यातात् अस्माकं देशस्य कारागृहात् अद्यपर्यन्तं केनापि पलायनं कर्तुं न शक्तम्। कस्याचित् मन्त्रस्य साहाय्येन शिशुरूपं धृतवान् भैरवः दण्डात् मुक्तः भवितुम् इच्छति। प्रायः अनन्तरं सः पुनः भैरवत्वेन परिवर्तितः भवेत्। भवान् तु भैरवस्य एव मरणदण्डं विहितवान् अस्ति। अतः शिशुरूपी भैरवः अपि दण्डनीयः एव। शिशुः इति यदि परित्यज्यते तर्हि अग्रे अपि एवमेव मन्त्रतन्त्राणां साहाय्येन अपराधिनः पलायनं कुर्युः। अतः एतस्मै दण्डः दातव्यः एव इति उक्तवान्। पश्चात् मणिध्वजः किञ्चित् कालं चिन्तनं कृत्वा, एषः शिशुः न दण्डार्हः, अतः एतं मम अन्तःपुरे एव पालयिष्यामि इति निर्णयं श्रावितवान्। एवं कथां समापितवान् वेतालः। भोः राजन्, मणिध्वजस्य न्यायनिर्णयविषये मम अनेके सन्देहाः सन्ति। शिशुरूपेण विद्यमानः भैरवः एव इति सर्वे अङ्गीकृतवन्तः। यदि सः रूपं परिवर्तयेत् तर्हि दण्डमुक्तः कथं वा भवेत्? अपि च अन्तःपुरे तस्य शिशोः पोषणेन लुण्टाकाय राजमान्यता दत्ता न भवति किम्? शिशौ करुणायाः प्रदर्शनं महाराजस्य दण्डनीतेः विस्मरणं स्मारयति खलु? मम प्रश्नानाम् उत्तरं जानन् अपि यदि न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भविष्यति इति उक्तवान्। तदा त्रिविक्रमः, मणिध्वजस्य न्यायनिर्णयः योग्यः एव अस्ति। शिशुरूपी भैरवः तु निरपराधी एव। राज्ञा दलपतिना सह प्रेषितं धनं तु कुत्रापि न लब्धम्। अतः भैरवः वस्तुतः दण्डार्हः न आसीत्। अपि च यदा भैरवः शिशुः अभवत् तदा आरभ्य एव सः स्वस्य पापजीवनाय तिरोदकं दत्त्वा नूतनं जीवनम् आरब्धवान् अस्ति। सन्न्यासिनः मन्त्रोपदेशस्य प्रधानं लक्ष्यम् आसीत् यत् भैरवस्य सन्मार्गनयनम्। शिशुरूपप्राप्तिः नाम पुनर्जन्म एव। तस्य पूर्वजन्मनः स्मरणं न भवति। एतैः सर्वैः कारणैः मणिध्वजस्य निर्णयः न्यायसम्मतः एव इत्यत्र नास्ति तिलमात्रेणापि सन्देहः इति उक्तवान्। एवं राज्ञः मौनभङ्गः यदा जातः तदा वेतालः शवेन सह अदृश्यः सन् पुनश्च वृक्षम् आरूढवान्।